यज्ञयेमा पुनीता बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगं रसं सर्पगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनेः सुदुघाहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवीर्देवै समाभृताः पावमानी स्वस्त्ययनेः सुदुघाहि घृतश्रुतः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीते सह मा पुनातु सोमः स्वस्त्या वरुणः समीक्ष्या यमो राजा प्रवृणाभिः पुनातु मा जातवेदा मोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः। व्रतञ्च श्रद्धाञ्चापे मे धेत्वा दीक्षितो अहम् यत्र ब्रह्म च क्षत्रं च सम्यं च उचरतः सः तल्लोकं पुण्यं प्रज्ञेशं यत्र देवा सहाग्निनाः यत्रेन्द्रश्च वायुश्च सम्यं च उचरतः सः तल्लोकं पुण्यं प्रज्ञेशं यत्र सेदिर्न विद्यते अग्नेषु नाद अग्नेषु पृच्छतां परोषापरो गन्धस्ते सोममवधो मदाय रसो अच्युतः सिञ्चन्ते परे सिञ्चन्त्युत्सञ्चन्ते पुनन्ते च सुराये बभ्रुवै मदे किं त्वा वदते किं त्वः धानावन्तं करम्भिणमपूपवन्तमुग्धिनम् इन्द्रप्रातर्जोषस्वनः बृहदिन्द्राय गायतमरोतो वृत्रहन्त माम् येन ज्योतिरजनयं वृता वृथो देवं देवाय जाग्रवे अध्वार्यो अद्रेभ्यः सुतज्ञ सोमं पवित्र आनया पुनेहेन्द्राय पातवे
यो भूतानामधिपतिर्यस्मिन् लोका अधिश्रुताः यैषे महतो महाज्ञस्तेन गृह्णामि त्वामहं मये गृह्णामि त्वामहम् उपयामगृहेतोऽस्यश्वेभ्यां वेषते योनिर्माद्येभ्यां त्वा उपयामगृहेतोऽस्यश्वेभ्यां त्वा सरस्वत्यै पेम्रायत्वा सूत्राम्ने येषते योनिरश्वेभ्यां त्वा सरस्वत्यै पेम्रायत्वा सूत्राम्ने प्राणपामे अपानपाश्च पुष्प श्रोत्रपाश्च मे वाचो मे विश्वभेषजो मनसोऽसि विलायकः अश्विना कृतस्य ते सरस्वती कृतस्य इन्द्रेण सूत्राम्ना कृतस्य उपाहोदस्य भक्षयामि समेद्ध इन्द्र उषसा मनेः के पुरोरुचा पूर्वकृद्वावृधानः प्रभर्देवैस्त्रघ्नशता वज्रा बाहुर्जघान वृत्रं विदुराववर नराशज्ञसः प्रतिशोरो मिमानस्तनो नप प्रत्ययज्ञस्य धामा गोभर्वपवान् मधुना समञ्जन् हिरण्यैश्चन्द्रे याजते प्रजेताः एळुतो देवैर्हरे वां अभिष्टिरा युक्पानो हविषा शब्दमानः पुरन्दरो गोत्रभिद्वज्रा बाहुरायात् यज्ञमुपनो जुषाणः जुषाण बर्हिर्हरे वान्न इन्द्रः प्राचेनज्ञ सेदत्प्रतिशा पृथिव्याः पुरुप्रथाः प्रथमानज्ञस्यो नमादित्यै रक्तं वसोभिः सजोषाः इन्द्रं दुरः कवश्यो धावमाना वृषाणयन्त जनाय स्वपत्नेः द्वारो देवेरभितो विश्रायन्ताग् सुवीरा वीरं प्रथमानामभिः उषासा नक्ता बृहति बृहन्तं पयस्वती सुदुघ्रेशोरमिन्द्रम् तन्तं ततं पेषसा संवयन्ते देवानां देवं यजतस्वरुक्मे देव्यामिमाः नामनोषः पुरुत्रा होतारा इन्द्रं प्रथमा सुवाचा मूर्धन्यज्ञस्य मधुना दधाना प्राचीनं ज्योतिर्हविषा वृद्धातः तिस्रो देवैर्बर्हिरेषा वर्धमाना इन्द्रं जुषाणा जनयो न पत्नेः अच्छिन्नन्तं त्वं पयसा सरस्वतीला देवे भारते विश्वतोर्तेः त्वाष्टादधच्छुष्ममिन्द्राय वृष्णपाको चष्टर्यशसे पुरोणे वृषाय जन्वृषाणां भोरे रेता मूर्धन्यज्ञस्य समाक्त्वदेवोन् वनस्पतिरवसृष्टो नपाशेस्मन्या समञ्जञ्छमितान देवः इन्द्रस्य हव्यैर्जठरं वृणानस्वदाति यज्ञं मधुना घृतेन त्वकानामिन्दं प्रतिशोर इन्द्रो वृषायमानो वृषभस्तोराषाड्
घृतप्रुष मनसा मोदमान स्वाहा देवा अमृता मादयन्ताम् आयातिन्द्रो वास उपानयेह स्तुतः साधमादस्तु सोराः आयातिन्द्रो वास उपानयेह स्तुतः साधमादस्तु सोराः वावृधानस्तवेषेर्यस्या पूर्वेर्द्योर्नक्षत्रमभिभूते पुष्यात् आन इन्द्रो दुराधान आसादभीष्टिकृतवसे यासदुग्रः ओज्येष्ठभर्नृपतिर्वज्रबाहुः सङ्गे समत्सोतुर्वणः प्रतन्योन् आन इन्द्रो हरेभर्यात्पच्छार्वाचेनो वसे राधासे च तिष्ठाति वज्री मघवा विरप्षेमै यज्ञमनो नो वाजासातो प्रातरमिन्द्रमभितार इन्द्रज्ञ हवे हवे सुहवज्ञ शोरमिन्द्रम् ह्वयामि शक्रं पुरोहतमिन्द्रज्ञ स्वस्तिनो मघवा धात्मिन्द्रः इन्द्रसूत्रामास्पवां अवोभिस्वमृळिको भवतु विश्ववेदः बाधतां वेषो अभयं गृणोतु सुवीर्यस्य पतयस्यामा तस्य वयज्ञसो मतौ यज्ञयस्यापे भद्रे सौमनसे स्यामा ससूत्रामास्ववां इन्द्रो अस्मे आराचिद्वेषस्तनुतर्यो योत आमन्द्रैरिन्द्रहरेभर्याहि मयूररोमभिः मा त्वा केचिन्नियमन्मिन्न पाशिनोति धन्वे वदां इहि ये वेदिन्द्रं वृषणं वज्रबाहुं वसिष्ठासो अभ्यर्चन्त्यर्कैः स नस्तुतो वीरवध्वातो गोमद्यो यं पादस्वस्तिभिः स्वधानः समेद्धो अग्निरश्विना तप्तो घर्मो विराट् सुतः दुहे धेनुः सरस्वते सोमज्ञ शुक्रमिहेन्द्रियम् तानोपाभिषजा सुतेष्विनो भा सरस्वती मध्वारजाग्ञसेन्द्रियमिन्द्राय पथिभर्वहन् इन्द्रायेन्दुज्ञ सरस्वते नराशज्ञसेन नग्नहुम् अधातामश्विना मधो भेषजं भिषजा सुते आजुह्वाना सरस्वतीन्द्रायेन्द्रियाणि वीर्यम् इलाभिरश्विना युषज्ञ समोर्जज्ञ सज्ञ रयिन्दधुः अश्विना नमोच सुतज्ञ सोमज्ञ शुक्रं परिश्रुता सरस्वती तमा भारद्वर्हिषेन्द्राय पातवे कवश्यो न व्यचस्वतिरश्मिभ्यान्नरो कवश्यो न व्यचस्वतिरश्मिभ्यान्नदुरो दिशाः इन्द्रो न रोदसी उभे दुहे कामान् सरस्वती
उषासा नक्तमश्विना दिवेन्द्रज्ञ सायमिन्द्रियैः सञ्जानने सुपेशसा समञ्जाते सरस्वत्या पातं नो अश्विना दिवा पाहि नक्तज्ञ सरस्वती देव्या होताराभिषजा पातमिन्द्रज्ञ सचा सुते तिस्रस्त्रेधा सरस्वत्यश्विना भारतीला तीव्रं परिश्रुता सोममिन्द्राय सुषुर्मदम् अश्विना भेषजं मधुभेषजन्नः सरस्वती इन्द्रे त्वष्टा यशश्रियज्ञ रोपज्ञ रोपमधु सुते रुदथेन्द्रो वनस्पतिशमानः परिश्रुता किलालमश्विभ्यां मधुदुहे धेनुः सरस्वती गोभिर्न सोममश्विनामासरेण परिश्रुता समाधातज्ञ सरस्वत्या स्वाहेन्द्रे सुतं मधु अश्विना हविरिन्द्रियन्नमोचर्धिया सरस्वती आशुक्रमासुरात्वसो मघमिन्द्राय जभ्रिरे यमश्विना सरस्वते हविषेन्द्रमवर्धयन् स बिभेद बलं मघन्नमोचा असुरे स च तमिन्द्रं पशवः स चाश्विनो भा सरस्वती दधाना अभ्यानोषत हविषा यज्ञयेन्द्रियैः इन्द्रियं दधुः सविता वरुणो भगः ससुत्रामा हविष्पातर्यजमानाय सच्चता सविता वरुणो दधत्यजमानाय दासुषे आदत्त नमोचर्पसो सूत्रामा बलमिन्द्रियं परो नक्षत्रमिन्द्रियं भगेन सविता श्रियं सूत्रामा यशसा बलं दधाना यज्ञमाशता अश्विना गोभिरिन्द्रियमश्वेभिर्वीर्यं बलम् हविषेन्द्रज्ञ सरस्वती यजमानमवर्धयन् साना सत्या सुपेशसा हिरण्यवर्तनेन सरस्वती हविष्मतेन्द्रकर्मसु नोवता ता भिषजा सुकर्मणा सा सुदुर्गा सरस्वती सवृत्रः शतक्रतुरिन्द्राय दधुरिन्द्रियं यवज्ञसुरामश्विना नमोचा असुरे स च पिपाणा सरस्वती इन्द्रं कर्म स्वावता पुत्रमेव पितरा अश्विनो भेन्द्रवथः काव्यैर्दग्सनाभिः यत्स्वरामं व्यपेपश्चेभिः सरस्वती त्वा मघवन्नभिष्णक् यस्मिन्नश्वासर्षभासा उक्षणो वक्षामेषा अवसृष्टा स आहूताः कीलालपे सोमा पृष्ठाय वेधसे हृदा मतिञ्जनयचारो मग्नये अहाव्यग्ने हविरास्येते शुचे वघृतं चम्बी वसोमाः वाजसनिज्ञरयमस्मे सुवेरं प्रशस्तं धेहि यशसं बृहन्तम्
अश्विना तेजसा चक्षुः प्राणेन सरस्वती वीर्यम् वाचेन्द्रोबलेनेन्द्राय दधुरिन्द्रियम् गोमदोषुणा सत्याश्वावत्यादमश्विना कर्ते रुद्रा नृपायम् न यत्परो नान्तर आदधर्षद्वृषन्वसो दुःशज्ञसोमर्त्यो रिपुः तान आवोह्लमश्विना त्रयं पिशङ्गसन्दृशम् धृष्ट्या वरिभोभिदम् तावकानः सरस्वते वाजभर्वाजिने पदे यज्ञं वाष्टधिया वासः तोदयित्रे सोनृतानां चेतं ते स्वमतीनां यज्ञं दध्ये सरस्वती महो अर्णः सरस्वते प्रचोदयति केतुना धियो विश्वा विराजते इन्द्रायाहि चित्रभानो सुता इमे त्वायवाः अन्वेभिस्तना पोतासाः इन्द्रायाहि धियेषितो विप्रजोतस्सुतावादः उपब्रह्माणि वाग्गताः इन्द्रायाहि तोतो जान उपब्रह्माणि हरिवः सुते दधिष्वनश्चनाः अश्विना पिबता मधुसरस्वत्या सजोषसा इन्द्रसूत्रामावृत्रः युषन्ताग्नसौम्यं मधु इमं मे वरुणश्रुधि हवमद्या च मृळया त्वामवस्वराजागे तत्त्वायामे ब्रह्मणा वन्दमानस्तदोषास्ते यजमानो हविर्भिः अहेळमानो वरुणेह बोध्युरोषज्ञ समान आयुः प्रमोषे वन्नोः अग्ने वरुणस्य विद्वान् देवस्य हेळो अवयासि श्रेष्ठाः यज्येष्ठो वह्ने तमश्वशोचनो विश्वात् वेषाग्नसे प्रमोमध्यस्मत् त्वन्नो अग्ने तमो भावोतेने दिष्ठो अस्या उषसो व्योष्टौ अवायक्ष्वनो वरुणज्ञररानो वेहि मृळिकज्ञ सुहवो न एधि महे मोषमातरज्ञ सुव्रतानामृतस्य पत्नी मवासे हुवेमा त्ववेक्षत्रामजरं देमरोचेज्ञ सुशर्माः नमदेतिज्ञ सुप्रणेतिम् दैवेन्नावज्ञस्वरित्रामनागसमस्रावन्ते मारोहे मा स्वस्तये सुनावमारोहे यमस्रावन्ते मनागसम् शतारित्राज्ञस्वस्तये आनो मित्रावरुणाघृतेर्गव्योदिमुक्षतम् मध्वारजाग्नसि सुक्रतु प्रभावासि श्रुतञ्जीवसे न आनो गव्योदिमुक्षतं घृतेन आमाझन
आमाजने श्रवयतैव न श्रुतं मे मित्रावरुणा वेप शन्नो भवन्तु वाजिनो हवेषु देवतातामितद्रावस्वत्ताः जाभयन्तो हिम्रगग्ञरक्षाग्ञसिसनेम्यश्मद्यूय वह्नमेवोः तेन अर्वन्तो हवनश्रुतो हवं विश्वे शृण्वन्तु वाजिनो मितद्रवः सहस्रसा मेधसा ता इवत्मना महोय धनज्ञ समेथेषु जभ्रिरे वाजे वाजे पदवाजिनो नो धनेषु विप्रा अमृतार्दज्ञा अस्य मध्वः पिबतमादयध्वं तृप्तायाद पथिभिर्देवयानैः समेद्धो अग्निः समेधासु समेद्धो वरेण्यः गायत्रे छन्द इन्द्रियन्त्र्यवर्गोर्वयो दधुः तनो न पाच्छुचौ रतस्तनोपाश्च सरस्वती उष्ण्यः छन्द इन्द्रियन्दित्यवाड् गौर्वयो दधुः ऋलाभिरग्निरेढ्यः सोमो देवो अमर्त्यः अनुष्टुप्छन्द इन्द्रियं पञ्चाभिर्गौर्वयो दधुः गोबर्हिरग्निः पोषण्वांस्तेर्नबार्हिरमर्त्यः बृहते छन्द इन्द्रियन्त्रे वत्सो गौर्वयो दधुः दुरो देवेर्दिशो महेर्ब्रह्मा देवो बृहस्पतिः पङ्क्तिं छन्द इहेन्द्रियं दुर्यवाड् गौर्वयो दधुः पुषे यह्वे सुपेशसा विश्वे देवा अमर्त्याः त्रेष्ठच्छन्द इहेन्द्रियं पष्ठवाड् गौर्वयो दधुः देव्याः ताराभिषजेन्द्रेण सयुजा युजा जगते छन्द इन्द्रियमनड्वान् गौर्वयो दधुः तिस्रगिला सरस्वते भारते मरुतो विशाः विराट् छन्द इहेन्द्रियं धेनुर्गौर्न वयो दधुः त्वष्टातुरेपो अद्भुत इन्द्राग्ने पुष्टिवर्धना विपदच्छन्द इन्द्रियमुक्षा गौर्नवयो दधुः शमितनो वनस्पतिः सविता प्रासुवन्भगम् ककुच्छन्द इहेन्द्रियं वशावेहत्वयो दधुः स्वाहा यज्ञं वरुणस्वक्षत्रो भेषजङ्कत् अतिच्छन्द इन्द्रियं बृहदृषभो गौर्वयो दधुः वसन्तेन ऋतुना देवा वसवस्त्रव्रताः स्तुताः कथं तरेण तेजसा कविरिन्द्रेवयो दधुः ग्रीष्मेण ऋतुना देवा रुद्राः पञ्चदशे स्तुताः बृहता यशसा हविरिन्द्रेवयो दधुः
बृहताय सा बलज्ञ हविरिन्द्रे वयो दधुः वर्षाभरतुनादित्यास्तोमे सप्तदशे स्तुतः वैरूपेण विशौजसा हविरिन्द्रे वयो दधुः शारदेन ऋतुना देवा एकविघ्नशर्भस्तुताः वैराजेन श्रिया श्रियज्ञ हविरिन्द्रे वयो दधुः हेमन्तेन ऋतुना देवास्त्रीणवे मरुतस्तुताः बलेन शक्परे सह हविरिन्द्रे वयो दधुः शैशिरेण ऋतुना देवास्त्रयस्त्रिग्श मृतास्तुताः सत्येन रेवते क्षत्रज्ञ हविरिन्द्रे वयो दधुः होता यक्षत्समिधाग्निमिलस्पादेष्विनेन्द्रज्ञ सरस्वती मजोधूम्रो न गोधूमैष्पबाले भेषजं मधु षष्पैर्न तेज इन्द्रियं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होदर्यजा होता यक्षत्तनो न पात् सरस्वतीमभिर्मेषो न भेषजं पथा मधुमता भरन्नश्विनेन्द्राय वीर्यं बदरेरुपवागाभिर्भेषजन्तोक्ताभ्यः पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षन्नराशज्ञसन्नमग्नहु होता यक्षन्नराशज्ञसन्ननग्नहुम्पतिज्ञ सुराय भेषजं मेषः सरस्वती विषग्रथो न चन्द्र्यश्विनोर्वपा इन्द्रस्य वीर्यम् बदरेरुपवागाभिर्भेषजन्तोक्माभ्यः पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षदिलेलित आजुह्वः सरस्वतीमिन्द्रम् बलेन वर्धयन् वृषभेण गवेन्द्रियमश्विनेन्द्राय भेषजम् यवैकर्कन्धोभिर्मधुलाजैर्नमासारं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षद्बर्हिरोर्णं मृदा विषङ्नात्या विषजाश्विना सरस्वतीमिन्द्रज्ञ होता यक्षद्बर्हिरोर्णं मृदा विषङ्ना सत्या विषजाश्विनाश्व शिशुमते भिषग्धेनुः सरस्वते भिषक् दुह इन्द्राय भेषजं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षद्वरोदिषः कवश्यो न व्यचस्वति रश्म्यभ्यः न दुरोदिष इन्द्रो न रोदसी दुघे दुहे धेनुः सरस्वत्यश्विनेन्द्राय भेषजम् शुक्रन्न ज्योतिरिन्द्रियं पयस्वमः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होता यक्षत्सुपेशसोषेण क्वं दिवाश्विना
समञ्जाते सरस्वत्या त्विषिमिन्द्रेण भेषजम् शेनो नरजसा हविर्हृदा श्रिया नमासरम्भय सोमः परिश्रुता घृतं मधुव्यन्वा यस्य होतर्यजा होता यक्षत्सुपेशसोषेण क्रन्दिवाश्विना समञ्जाते सरस्वत्या त्विषिमिन्द्रेण भेषजाम् शेनो नरजसा हृदा श्रिया नमासरम्भय सोमः परिश्रुता घृतं मधुव्यन्वाजस्य होतर्यजा होता यक्षद्दैव्या होतारा विषजाश्विनेन्द्रन्न जागृविदिवानक्तन्न भेषजैः सोषज्ञ सरस्वती भिषगिन्द्राय दुह इन्द्रियं वय सोमः परिश्रुता घृतं मधुव्यन्वाजस्य होतर्यजा होता यक्षद्दैव्या होतारा भिषजाश्विनेन्द्रन्न जागृविदिवानक्तन्न भेषजैः सोषज्ञ सरस्वते भिषक्सीसेन दुह इन्द्रियं पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाजस्य होतर्यजा होता यक्षत्तिस्रो देवेर्न भेषजन्त्रयस्त्रधात वोपसो रूपमिन्द्रे हिरण्यय मश्विनेळो न भारते वाचा सरस्वती मह इन्द्राय दुह इन्द्रियं पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाजस्य होतर्यजा होता यक्षत्सुरेत समर्षभन्नर्यापसन्वष्टारमिन्द्र मश्विनाभिषजन्न सरस्वती मोजो न ज्योतिरिन्द्रियं प्रको नरभसोऽभिषक् यशस्वराया भेषजग्श्रिया नमासारं पयस्वामः परिश्रुता घृतं मधुव्यन्वाजस्य होतर्यजा होता यक्षद्वनस्पतिर्गशमितारगशतक्रतं भीमन्नमन्यज्ञ राजानं व्याघ्रन्नम साश्विना भामज्ञ सरस्वती भिषगिन्द्राय दुह इन्द्रियं पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाजस्य होतर्यजा होता यक्षदग्निज्ञस्वाहाजस्य स्तोकानाग स्वाहा मेधसां पृथक् स्वाहाच्छागमश्वेभ्याग स्वाहा मेषज्ञ सरस्वत्यै स्वाहा ऋषभमिन्द्राय सिंहाय सहस इन्द्रियज्ञ स्वाहाग्निर्नभेषजज्ञ स्वाहा सोममिन्द्रियम् स्वाहेन्द्रज्ञ सुत्रामाणज्ञ सवितारं वरुणं भिषजां पतिज्ञ स्वाहा वनस्पतिं प्रियं पाथो न भेषजाम् स्वाहा देवा आज्यपाजोषाणो अग्निर्भेषजं पयस्वामः परिश्रुता घृतं मधुव्यन्त्वाजस्य होतर्यजा अवान्तरदीक्षामित्यवान्तरदीक्षाम् उपैतीत्युपएति भ्रातृव्याभिभूत्या इति भ्रातृव्या अभिभूत्यै भवति आत्मना आपरेति अस्य भ्रातृव्यः भवति
आत्मानम् एव दीक्षया पाति प्रजामिति प्राजा अवान्तरदीक्षयेत्यवान्तरा दीक्षया सन्तरामिति संतरा मेखलां समायच्छत इति सम् आयच्छते प्रजेति प्राजा हि आत्मनः अन्तरतरेत्यन्तरातरा तप्तव्रत इति तप्ता व्रतः भवति मदन्तीभिः मार्जयते निरितिः अग्निः शीतेनावायति समिध्या इति सम् इध्यैयाते अग्ने रुद्रिया तनूः इति आह स्वया एव एनत् देवतया व्रतयति सयोनित्वायेति सयोनित्वाया शान्त्यै तेषाम् असुराणां तिस्रः पुरः आसन् अयस्मयी अवमा अथ रजता अथ हरिणी ताः देवाः जेतुं न अशक्नुवन् ताः उपसदेत्युपासदा एव अजिगीषन् तस्मात् आहुः यः च एवं वेद यः च न उपसदेत्युपासदा वै महापुरमिति महापुरं जयन्ति इति ते इषुं समिति अकुर्वत अग्निम् अनीकं सोमं शल्यं विष्णुं तेजनं ते अब्रुवन् कः इमाम् असिष्यति इति रुद्रः इति अब्रुवन् रुद्रः वै क्रूरः सः अस्यतु इति सः अब्रवीत् वरं वृणै अहम् एव पशूनाम् अधिपतिरित्यधिपतिः असानि इति तस्मात् रुद्रः पशूनाम् अधिपतिरित्यधिपतिः तां रुद्रः अवेति असृजत् सः तिस्रः पुरः भित्त्वा एभ्यः लोकेभ्यः असुरान् प्रेति अनुदत यत् उपसद इत्युपासदः उपसद्यन्त इत्युपासद्यन्ते एन अन्या आहुतिमित्याहुतिं पुरस्तात् जुहुयात् यत् अन्याम् आहुतिमित्याहुतिं पुरस्तात् जुहुयात् अन्यत् मुखं कुर्यात् सुर्वेण आघारमित्याघारम् एति घारयति यज्ञस्य प्रज्ञा अत्या इति प्राज्ञात्यै पराङ् अतिक्रम्येत्यतिक्रम्य जुहोति पराचः एव एभ्यः लोकेभ्यः यजमानः भ्रातृव्यान् प्रेति नुदते पुनः अत्याक्रम्येत्यति आक्रम्य उपसदमित्युपासदं जुहोति प्रणुद्येति प्रानुद्य एव लोके एभ्यः लोकेभ्यः भ्रातृव्यान् जित्वा भ्रातृव्यलोकमिति भ्रातृव्यलोकम् अभ्यारोहतीत्यभि आरोहति देवाः वै याः प्रातः उपसद इत्युपासदः उपासीदन्नित्युपासीदन् अह्नः ताभिः असुरान् प्रेति अनुदन्तायाः सायं रात्रियै ताभिः यत् सायं प्रातरिति सायं प्रातः उपसद इत्युपासदः उपसद्यन्त इत्युपासद्यन्ते अहोरात्राभ्यामित्यहः रात्राभ्याम् एव तत् यजमानः भ्रातृव्यान् प्रेति नुदते याः प्रातः याज्याः स्युः ताः सायं पुरोऽनुवाक्या इति पुरः अनुवाक्याः कुर्यात् अयातयामत्वायेत्ययातयामात्वाय तिस्रः उपसद इत्युपासदः उपेति एति त्रयः इमे लोकाः इमान् एव लोकान् प्रीणाति षट् समिति पद्यन्ते षट् वै ऋतवः ऋतून् एव प्रीणाति द्वादश अहीने सोमे उपेति एति द्वादश मासाः संवत्सर इति संवत्सरः संवत्सरमिति संवत्सरम् एव प्रीणाति चतुर्विंशतिरिति चतुर्विंशतिः समिति पद्यन्ते चतुर्विंशतिरिति चतुर्विंशतिः अर्धमासा इत्यर्धमासाः अर्धमासानित्यर्धमासान् एव प्रीणाति आर अग्रामित्यारा अग्रा अवान्तरति अस्मिन् मे लोके अर्धुकं स्यात् इति
एकम् अग्रे अथ द्वौ अथ त्रीन् अथ चतुरः एषा वै आराग्रेत्यारा अग्र अवान्तरदीक्षेत्यवान्तरदीक्षा अस्मिन् एव अस्मै लोके अर्धुकं भवति संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयोवतीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभात् सम्भाद् ज्योतिष्मागस्तेजस्वानातपग्गस्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा अम्मा जयलक्ष्मी वरलक्ष्मी संग्राम वीरलक्ष्मी प्रियुरालवै हरिकी बेरसितिवम्मा పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన పాలజల నిధిలోని పసనైన మీగడ మేలిమి తామిరలోని మిన్సువాసన నీలవర్ణునురముపై నిండిన నిధానమవై నీలవర్ణునురముపై నిండిన నిధానమవై
వరలక్ష్మి సంగ్రామ వీరలక్ష్మి ప్రియురాలవై హరికి బెరసితివమ్మా. परो वरीयसीमिति परः वरीयसी इम् अवान्तर दीक्षामित्यवान्तर दीक्षाम् उपेति इयात् यः कामयेत अमुष्मिन् मे लोके अर्धुकं स्यात् इति चतुरः अग्रे अथ त्रीन् अथ द्वौ अथ एकम् एषा वै परो वरीयसीति परः वरीयसी अवान्तर दीक्षेत्यवान्तर दीक्षा अमुष्मिन् एव अस्मै लोके अर्धुकं भवति सुवर्गमिति सुवहागं वै एते लोकं यन्ति सुवर्गमिति सुवहागं वै एते लोकं यन्ति ये उपसद इत्युपासदः उपयन्तीत्युपायन्ति तेषां यः उन्नयत इत्युत् नयते हीयते एवासः न उदिति अनेषि इति सु उन्नीयमिति सु उन्नीयम् इव यः वै स्वार्थे तामिति स्वार्थ इतां यतां श्रान्तः हीयते उतासः निष्ट्याय सः वसति तस्मात् सकृत् उन्नीयेत्युत्नीय न अपरम् उदिति नयेत दध्ना उदिति नयेत एतत् वै पशूनां रूपं रूपेण एव पशून् अवेति रुन्धे यज्ञः देवेभ्यः निलायता विष्णुः रूपं कृत्वा सः पृथिवीं प्रेति अविशत् तं देवाः हस्तान् सगम्रभ्येति संरभ्य ऐच्छन् तम् इन्द्रः उपर्युपरीत्युपरि उपरि अतीति अक्रामत् सः अब्रवीत् कः मा अयम् उपर्युपरीत्युपरि उपरि अतीति अक्रमीत् इति अहम् दुर्ग इति दुहुगे हन्ता इति अथ कः त्वम् इति अहम् दुर्गादिति दुहुगात् आहर्तेत्याहर्ता इति सः अब्रवीत् दुर्ग इति दुहुगे वै हन्ता अवोचथाः वराहः अयम् वाममोष इति वाममोषः सप्तानां गिरीनां परस्तात् वित्तं वेद्यम् असुराणां बिभर्ति तं जहि यदि दुर्ग इति दुहुगे हन्ता सः हन्ता असि इति ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्पं वै पूर्णाहुतिः सर्पमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। భాగ్యంబు దేవర చిత్తము మాకు పని
अडरी